अथ श्री शैलपुत्री स्तोत्रम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी
शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां
नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने
लज्जारूपा महेश्वरी। हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता। फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां। वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां। प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां। नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां। कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं। क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी। धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी। सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी। भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी। हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता। फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां। वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां। प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां। नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां। कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं। क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी। धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी। सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी। भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी। हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता। फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां। वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां। प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां। नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां। कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं। क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी। धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्।
त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं
पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु
मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं
प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरतारिणी धनैश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिस्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा।